क्रन्दनेन निमिषेण जिष्णुना यत्कारेण दुष्यवनेन धृष्णुना तदिन्द्रेण जयत तत्सहध्वञ्जिधो नर इषोऽस्तेन वृष्णा स इषोऽस्तैः स निषङ्गिभिर्वसी सग्गुस्रष्टा स युध इन्द्रो गणेन सगम् सृच्छदित् सोमपापाः शिर्ध्योऽर्धधन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीया रथेन रक्षोः मित्रागम् अपबाधमानः प्रभञ्जन् सेना प्रमुनो युधा जयन्नस्माकमेऽध्यवितारथानाम् गोत्रभिदम् गोविदम् वज्रबाहुम् जयन्तमज्वः प्रमुनन्तमोजसा इमगुम् स जाता अनवीरयुद्धमिन्द्रगुम् सखायो मृषगुम् रबध्वम् बलविज्ञायत्सविरः प्रवीरः सहस्वामवाजीतः मान उग्रः अभिवीरो अभिसत्त्वा सहोजाजैत्रमिन्द्रधमातिष्ठ गोविदो अभिगोत्राणि सहतागाहमानो दायो वीरः शतमन्यरिन्द्रः दुश्चवनः प्रतनासादयुध्योऽस्माकम् सेना अवतप्रयुत्सु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा यज्ञः पुर एतु सोमः देवसेनानामभिभञ्जतीनाम् जयन्तीनाम् मरुतायन्त्वग्रे इन्द्रस्य वृष्णावरणस्य राज्ञ आदित्यानाम् मरुतागुम् शुद्ध उग्रम् महामनसाम् भवनश्च वानाम् घोषो देवानाम् जयतामुदस्माद् अस्माकमिन्द्रः समृते शुध्वजे स्वस्माकम् या इषवस्ता जयन्तु अस्माकम् वीरा उत्तरे भवन्त्वस्मान् देवा अवताहवेषु